वन्देऽहं श्रीगुरः श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश्च श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादं श्रीविशाखान्वितांश्च वन्दे गुरुनीशभक्तानीशमीशावतारकान् तत्प्रकाशांस्तचक्षते कृष्णचैतन्यसंयुतम् अथ श्रीमद्भागवत महापुराणम् दशमस्कन्धः द्वितीयोऽध्यायः पंचविंशतिः श्लोकः ब्रह्मा भवश्च तत्रेत्य मुनिभिर्नारदादिभिः देवैः सानुचरैः साकं गिरिभिर्वृषणमयेडयन् सत्याव्रतं सत्यपरं त्रिसत्यं सत्याश्रयोनिं निहितं च सत्ये सत्यस्य सत्यामृतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नः एकायनसौ द्विफलस्त्रिमूल चतुरसा पञ्चविधा षडात्मा सप्तत्वगष्टो विटपो नवाक्षो दशच्छ्वदेर्विखगयादिवृक्ष त्वमेक एवास्य शतः प्रसूतिः तं सन्निधानं तमनुग्रहश्च तन्मायया संवृतचेतसस्त्वां पश्यन्ति नानाविपश्चितो ब्रह्मा भवाचः नारदादिभिः सानुचरैः देवैः साकं देवैः सहितं कंसकारागारे गिरिभिः वृषणम् ईडतु सत्यव्रतं सत्यपरं त्रिसत्यं सत्यश्रोणिं नीतं च सत्ये वृषणं वर्षति कामान् इति वृषणं सर्वेषां धर्मार्थ काम मोक्षादि पुरुषार्थ चतुष्टयं प्रदाति रम्याभिः गिरिभिर्वृषणं कामवैषिणं मेढ्यं स्तुष्टुः श्रीधरस्वामिपादः इति श्रीस्वामिपादः प्रतिश्रुतं सत्यं कृतमिति दृष्टः सन्तः सत्वत्तेनैव प्रथमं स्तुवन् प्रतिश्रुतं सत्यं कुरु भगवन्तः भगवता यत् प्रतिश्रुतं तत् सत्यं कुर्वन्ति अधुना भगवदवतारपूर्वे किञ्चित् दिवसपूर्वे कंसकारागारे देवकी गर्भस्थित भगवन्तं देवाः स्तुवन्ति देवाः स्तुवन्ति सत्यव्रतं सत्यपरं त्रिसत्यं सत्यं व्रतं संकल्पयश्च तं सत्यव्रतं सत्यं व्रतं संकल्पं यश्च तं सत्यव्रतं प्रथम विशेषणं प्रयुक्तं सत्यव्रतं सत्यपरं सत्यं परं श्रेष्ठं प्राप्ति साधनं यस्मिन् तं सत्यं परं श्रेष्ठं प्राप्ति साधनं यस्मिन् तं त्रिसत्यं सत्यव्रतं सत्यपरं त्रिसत्यं त्रिषु अपि कालेषु सृष्टेः पूर्वं प्रलयानन्तरं च सृष्टेः पूर्वं प्रलय अनन्तरं च त्रिषु एव कालेषु स्थितिसमये च सत्यम् अव्यभिचारेण वर्तमानम् किमपि परिवर्तनं नास्ति क्षयं नास्ति व्ययं नास्ति अव्ययं सत्यव्रतं सत्यपरं त्रिसत्यं त्रिषु एव कालेषु
सृष्टेः पूर्वं त्रिषु अपि कालेषु सृष्टेः पूर्वं प्रलयानन्तरं स्थिति समये च अव्यभिचारेण वर्तमानम् अतः त्रिसत्यम् सत्यस्य योनिम् इति सत् शब्देन पृथिवी अप तेजांसी त्वत् शब्देन वायु आकाशो वाह्याकाशो सत्यस्य योनि पृथ्वी अप तेज वायु आकाश एवं सत्य त्यच्च सत्यम भूत पंचकम सत्य त्यच्च त्य वाह्याकाशो सत्शब्देन पृथ्वी अप तेजांसी अतः सत्य पंचभूत पंचकम सत्यस्य योनि भूत पंचकस्य योनि उत्पत्ति स्थानं यः तत्सत्यमित्याचक्षते इति श्रुतेः प्रमाणम् वेद प्रमाणं तत्सत्यम् इति आचक्षते पंचभूतानि तस्य योनिं कारणम् अनेन पूर्वं वर्तमानतोक्त्वा तथा सत्ये तस्मिन्नेव निहितम् अन्तर्यामितया स्थितम् निहितं च सत्ये तस्मिन्नेव पंचभूतेषु अन्तर्यामितया स्थितम् सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य पंचभूता पृथ्वी अप तेज वायु आकाशः तस्य योनिं कारणं सत्यस्य योनि निहितं तस्मिन्नेव निहितं अन्तर्यामितया स्थितम् अनेन स्थिति समयेपि सत्यत्वम् उक्तम् स्थिति समयेपि अन्तर्यामितया भूतेषु स्थितम् तथा सत्यस्य सत्यं तस्यैव सत्यस्य सत्यं पारमार्थिकं तन्नाशे अपि अवशिष्यमाण रूपम् अनेन प्रलयेषु अवधित्वेन सत्वत्वं दर्शितम् सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यं पारमार्थिकं तन्नाशे अपि अवशिष्यमानम् प्रलयेषु अवधित्वेन प्रलय परिवर्तित्वेन सत्वत्वं दर्शितम् एवं त्रिसत्यत्वम् उपादितम् त्रिसत्यत्वं त्रिषु एव कालेषु सृष्टेः पूर्वं प्रलयानन्तरं स्थिति समये च सत्यस्य सत्यं ऋत सत्य नेत्रं ऋतं श्रोणितावाणी सत्यं समदर्शनं तथा भगवता व्याख्यास्यमानत्वात् सत्यं च समदर्शनं ऋतं च श्रोणितावाणी कविभिः परिकीर्तिता इति ऋत सत्य नेत्रं ऋतं श्रोणितावाणी सत्यं समदर्शनं ऋत सत्य नेत्रं तयोर्नेत्रं नयन साधनं नेतारं प्रवर्तकम् इति यावत् एवं सर्व प्रकारेण सत्यात्मकं त्वां भगवन्मयं शरणं प्रपन्नः प्राप्ताः वयं सर्वे शरणं प्राप्ताः ऋतसत्यनेत्रं सुनीतावाणी ऋतं सत्यं समदर्शनं नेत्रं नयन साधनं नेतारं प्रवर्तकम् इति यावत् एवं प्रकार सर्व प्रकारेण सत्यात्मकं त्वां शरणं प्रपन्नः श्रील जीव गोस्वामी प्रभु कृता वैष्णव तोषण्या तत्र बंधनागारे आदि शब्देन सनकादिभिः तेषु श्री नारदस्यादित्वं नारदादिभिः केवलं परम भक्त्यार
परममत्यारमत्वेन मुख्यत्वात् परमभक्त्यारमत्वेन मुख्यत्वात् श्री हरिवंशस्तस्य भगवदवतारार्थ तदीय प्रयत्न विशेषस्य सफलतया प्रहर्षेण सर्वेषां तेषामग्रतो आगमनच्च शानुचरी गन्धर्वादि सहितै ऐडयन् ईड्यतो द्वीपेऽपि वाच्ये बहुत्तमहर्षं किं वागमने मुन्यादीनां पश्चात् भावेन प्राधान्यात् सहार्थयोगस्तृतीया च स्तुतौ तु च सर्वेषां योगपद्येन प्राधान्यादेव कर्तृत्वमिति तो मुन्यादिभिरनुगतौ पूर्वमागतौ च पश्चात् ते च तौ च युगपदेव तुष्टुः इत्यर्थः। पूर्वं तेषाम् अन्नप्रधान कर्तृत्व नैक कर्तृत्वाविरोधात् त्वायोगाच्च। द्विवचन प्रयोग कथम ब्रह्माभवश्च तत्रैक्त मुनिभिर्नारदादिभिः देवैः सानुचरैः साकं गिरिभिर्ऋषणम् ईडतुः। पूर्वं आगमने मुन्यादिनां पश्चात् भावेन प्राधान्यात् सहर्थयोगस्तृतीया च स्तुतौ तु च सर्वेषां योगपद्येन प्राधान्यादेव तौ मुन्यादिभिरनुगतौ पूर्वमागतौ सनकादिः नारदादिः ब्रह्माभवश्च सर्वे देवाः कंसकारागारे देवकीगर्भस्थितः भगवन्तः स्तुतिः कुर्वन्ति। सत्यव्रतमिति व्रतं परिश्रुतं यः कश्चित् संकल्पोऽपि सत्यः किं पुनर्व्रतरूप इत्यत्र अवतारणमिति युक्तमेवेति भावः। सत्यव्रतं परिश्रुतं यः कश्चित् संकल्पोऽपि सत्यः किं पुनर्व्रतरूप अवतरणं युक्तमेव। परिश्रुतं कश्चिदपि वाक्यं सत्यं सत्यव्रतं सत्यपरं सत्यव्रतत्वादेव सत्यप्रिय भवान् तच्च तव प्रीतिं ज्ञात्वा विद्यमानं चेत् श्रेष्ठं भवति श्रेष्ठत्वं च तस्य तत्प्राप्ति साधनता आपन्नत्वमेवेति तथा ते व्याख्यातमेव। अतः स्वत्याक्रोशनेन धरण्यापि त्वं प्राप्त इति भावः। स च धर्म महासत्यस्य तव युक्त एवेत्याहुति सत्यम्। अतः कलेः प्रथमांशमभिव्याप्य त्रियुगस्वापि तवावतारयं नायुक्त इति भावः। त्रिसत्यमेव सत्यस्य योनिमित्यादि विशेषणत्रयेण उपपादितं सत्यस्य सत्यमिति असंहिता निर्देशेन कालव्यवधानात् पूर्व गुरुत्वम् अनुभूय पादान्तवत् स काकु गानप्लुतेन ततस्तथैव छन्दानुरोधेन पठनीयं तवेदं सत्यव्रतत्वं त्रिसत्यत्वं च चित्रमित्याहुरुतेति सत्या प्रिया च यावाक् सा शृणिता शैवरितं समय व्यभिचारे यद्ज्ञानं तत्सत्यं तैरपि प्रवर्तकं प्रकाशकं वा इति तस्य तैर्वाङ्मनस धर्मयोर् अव्यभिचारित्वं कैमुत्येन नानीतन्। वैदिकरूपयः परमयस्तयः परमाश्रयत्वेन त्रिसत्यत्वमपि अतो भवत्प्रसादादेव वयमपि भवन्तं जानीमश्चेति अनुग्रहान्तरं च सूचितं अन्यत्र हि तत्र सृष्टेः पूर्वमित्यनेन भूतकालस्य वैशिष्ट्यमुक्तं प्रलयान्तरमित्यनेन भविष्यत्कालस्य स्थितिसमयमित्यनेन वर्तमानस्य इति ज्ञेयं यद्वा व्रतं सत्यव्रतं सकृदेव प्रपन्नोऽयं तवास्मीति च याचते अभयं सर्वदा तस्मै ददाम्येतद्व्रतं मम इति भगवतः इति लक्षणं सत्यव्रतं भगवतः व्रतं सकृदेव प्रपन्नः तवास्मीति च याचते अभयं सर्वभूतेभ्यः ददामि एतद् व्रतं मम अभयं सर्वदा तस्मै ददामि एतत् मम व्रतं
सत्यव्रतम सत्यपरम त्रिसत्यम अतो यादवादी स्वभक्तानाम अभयार्थम पया अवतीर्ण युक्तमेवेति भाव। यादवादीनां रक्षार्थम अभयार्थम सर्वदा अभयं तस्मै ददामि। एतत् प्रपन्नानां यादवादीनां अभयार्थम भक्तानां स्वभक्तानां अभयार्थम तया अवतीर्णं युक्तम् एवैति भावः। यतः सत्यपरं सदा सर्वदा मिथ्यारहितम् इत्यर्थः। सदा सर्वदा मिथ्यारहितं सत्यपरं सत्यव्रतं सत्यपरं त्रिसत्यम्। अतएव त्रिसत्यं यतः सत्यस्य व्यावहारिकसत्यस्य प्रपञ्चस्य ओनिमित्यादि ननु देवकी गर्भे प्रविष्टस्य कथं सत्त्वयोनित्वादिकं तत्राहु सत्यात्मकं। सत्यः विकाररहित आत्मा श्रीमूर्ति यस्य तम अन्यत् समानम्। अभिनव रूपेण विश्वनाथ चक्रवर्ती पाद कृतः सारार्थदर्शी वृषणं लीलामृत वर्षिणं कृष्णमम्बुदं ब्रह्मा भुवन चतुर्दश केदार महाकृषिवलैव भवश्चल्लासित साधु पक्ष नृत्य विनदी महानीलकण्ठैव नारदादिभिस्तदेक जीवनिर्महासुत्कण्ठ चातकैरिव देवैः कंस जरासन्धादि दावानलावृतिर्महामतङ्गजैरिव स ओडयन् एडत तुष्टुभुरिति यावत् बहुवचनम् आशम्। कृष्णं वृषणं लीलामृत वर्षिणं कृष्ण रूप अम्बुदं अम्बुदं लीलामृत वर्षिणं कृष्णाम्बुदं ब्रह्मा भुवन चतुर्दश केदार महाकृषि बलैव चतुर्दश भुवन यस्य कृषि क्षेत्र स ब्रह्मा अमृत वर्षि कृष्णाम्बुदं वीक्ष्य भवश्चल्लासित साधु पक्ष नृत्य विनोदी महानीलकंठ महामयूरैव नारदादिभिः सदेक जीवनिर्महासुत्कण्ठ चातकैरिव ब्रह्मा महानीलकण्ठैरिव नारदादिभिः चातकैरिव चातक यदा केवलं वर्षधारा सिंचितो जलमेव पीबति नान्यः एवं प्रकारेण नारदादिभिस्तदेक जीवने कृष्णैक जीवन यस्य नारदादिभिः नारदादि सनकादि भक्तः महासुत्कण्ठ चातकैरिव कृष्णाम्बुद वर्षिणं वीक्ष्य ब्रह्मा महानीलकण्ठैव नारद सनकादि भक्तः महासोत्सह चातकैरिव देवैः देवः किमर्थमुल्लसितः कंस जरासन्धादि दावानलावृते महामतङ्गजैरिव कंस जरासन्ध आदि दावानलावृते महामतङ्गजैरिव देवः सर्वेषां अमृतवर्षणकारी कृष्णाम्बुदं महाकृषिवल ब्रह्मा चतुर्दश भुवनात्मक तस्य क्षेत्र कृषि क्षेत्र महानीलकण्ठैव चातकादिरिव नारदादि तदेक प्राणत्व तदेक जीवन महासुत्कण्ठ चातकैरिव देवैः महादावानलग्रस्त कंस जरासन्धि दावानलग्रस्त महामतङ्गजैरिव सह ऐडयन् तुष्टुः यदा अम्बुदं वर्षति दावानल निर्वापति चातकः जीवनं प्राप्नोति। ई कथा महाकृषिवल कृषकः सुत्कण्ठः अपेक्षते कृषकः नृत्यन्ति ब्रह्मा महाकृषके कृषिवलैव नारदादि शुद्ध भक्ताः तदेक जीवनः चातकैरिव
देवः कंस जरासंध दावानलो दग्धा मतंगजेरिव दुष्टो वृषणम पैडयन् वृषणम वर्षति कामं आकर्षति क्लेशान् भक्तानां कृते नरदादि भक्तानां कृते लीलामितवर्षिण्यम् ब्रह्मादि कृते जगद्रक्षणम् देवादि कृते कंस जरासन्ध दावानलात् मोचनम् सत्यव्रतं सत्यपरं त्रिसत्यं त्वमेव वास्तवं वस्तु संसारे अस्मिन्नेव वास्तवे संसारे त्वमेव वास्तवं वस्तु तं भक्तिर्गम्यसे नान्यरिति स्तुत्यर्थ ईक्षितः तं भक्तिरवगम्यते न अन्ये भक्तः जानन्ति स्वभक्त पालनैक व्रतत्वा नित्य सत्यत्वाच्च तमेव प्रपत्तिः इत्याहु सत्यव्रतम सत्यव्रतम यश शरण यज्ञम प्रपत्ति अत्र वदतु इदं जगते है इदं जगते सः सत्यम् इति अन्य एव सर्वं मिथ्या इदं जगते सः सत्यम् अन्यत्र सत्यमेव इति वदति न वदति अन्यत्र सत्यमेव सत्यं न शक्नुमः इत्र अत्र त्वमेव वास्तवं वस्तु अस्मिन् संसारे अर्थे किम् अर्थं कर्तुम् अस्मिन् अवास्तवे इदं संसारे एव सर्वं भूपे अस्मिन् संसारे स्तुति कृत्वा अस्मिन् संसारे कृष्ण अवतारयति पंचकारागारे अस्मिन् अवास्तवे संसारे त्वमेव वास्तवं वस्तु सत्यव्रतं सत्यव्रतं किमर्थं सत्यव्रतं व्रतं किं व्रतं सकृदेव प्रपन्नयस्तवास्मीति च याचते भगवता रामचन्द्रेण इदं श्लोककलित वाल्मीकि रामायण अभयं सर्वदा तस्मै ददाम्येतत् व्रतं मम सकृदेव प्रपन्नोयस्तवास्मीति तव अस्मि सकृदेव प्रपन्नस्तवास्मि इति याचते सर्वदा तस्मै अभयं ददामि एतत् मम व्रतं भगवतः व्रतम् इति तदुक्ते न च स्वभक्त पालक देवतान्तर वत्वम् अनित्य अनुत्कृष्टश्च इत्यः स्वभक्त पालक देवताः अपि स्वभक्तानां पालकः न च स्वभक्त पालक देवतान्तर तम् अनित्यम् अनुत्कृष्ट तम् एवं विधानम् सत्यः सर्वकाल देशवर्ती पर श्रेष्ठ सत्यपरम सत्यव्रतम सत्यपरम सर्व काल देशवर्ती पर श्रेष्ठश्च तम यद्वा सत्यं सत्यनामानं कृष्णस्य एकनामः सत्यं सत्ये प्रतिष्ठितः कृष्णः सत्यमत्र प्रतिष्ठितं सत्यात् सत्य गोविन्दस्तस्मात् सत्य ही नामतः इति उद्यम पर्वणि महाभारते परं परमेश्वरं सत्यव्रतं सत्यपरं सत्यं कृष्णं परमेश्वरं तद् बुद्धिबलादयोपि सत्या एव इत्याहु तीस्र ज्ञान बल क्रिया शक्तये सत्याय शतं न तस्य कार्यं करणं च विद्यते न तत्समश्चाव्यधिकश्च दृश्यते परास्य शक्तिर्विविधैव श्रूयते स्वाभाविकी ज्ञान बल क्रिया च इति उपनिषदुक्तेः तदंसापि सत्या
तदंसा कृष्णस्य अंश अवतारः स्वांशापि सत्या मत्स्य कुर्मादयः। अवतार वृंदस्य योनिम उद्गम स्थानम अवतारिणम। सत्यस्य योनिम सत्य रूपम। सत्यस्य अवतार वृंदस्य योनिम उद्गम स्थानम अवतारिणम कृष्णम पृष्ठभू सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिम निहितं च सत्ये तद्भ्रमापि नित्यम् इत्याहु निहितं सन्निहितं स्थितं सत्ये स्थितं। मथुरा वैकुंठ आदि लोके किंच सारस्य सार इति वत् समस्त चिद वस्तु सारस्त्वमेव इत्याहु सत्यस्य सत्यम इति। सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये निहितं च सत्ये नित्य धामे स्थितः तद्धामापि सत्य धाम सत्य। मथुरा वैकुंठादि सारस्य सार इति वत् समस्त चिद्वस्तु सारस्त्वमेव इत्याहु सत्यस्य सत्यम् इति। सत्य चित् वस्तु तस्य सार यद्वा सत्यस्य यत्किंचित् कालवर्तिनां ऐक प्रपंचस्य प्रकाशकत्वात् सत्यं सत्यस्य सत्यं यत्किंचित् कालवर्तिनां माइक प्रपंचस्य प्रकाशकत्वात् सत्यं सर्वकालवर्तिनां चक्षुषश्चक्षुरुषा श्रोत्रस्य श्रोत्रम् इति वत् सत्यं ये वेदं विश्वमसृजत् इति माधवभाष्ये प्रमाणितो श्रुतेः। चक्षुषश्चक्षुरुतो श्रोत्रस्य प्रकाशक यत्किंचित् माइक वस्तु सत्योत्तम प्रकाशक सत्यस्य सत्यं। हे ऋत नित्य सत्य स्वरूप ऋत सत्य नेत्र ऋत नित्य सत्य स्वरूप सत्यं नेत्रं सर्वेन्द्रियोपलक्षकं नयनेन्द्रियं यस्य तं सत्य आत्मा श्री विग्रह यस्य तं। सत्यं नेत्रं ऋत सत्य नेत्रं सत्यं नेत्रं सर्वेन्द्रियोपलक्षकं नयनेन्द्रियं यस्य तं सत्यात्मा श्री विग्रह यस्य तं। सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यामृत सत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्ना एवं विधं त्वां वयं शरणं प्रपन्नाः।